ओम हरिं मा समुद्रस्य समुद्रस्य त्वावगाग्नेः परिव्ययामसि पावकस्मृगुं शिवो हिमस्य त्वा जरायुनाग्नेः परिव्ययामसि पावकस्मृगुं शिवो उपज मन्नुपः वेदसे वदरते यदि क्वाग्ने पितममामपामसि मण्डूकी ताविरागैः सेमं नो यज्ञं पावकवर्णगुं शिवं कृधि अवमपामिदं न्ययन् गुं समुद्रसन्निवेशयन्नं प्रज्ञास्ते सुपन्तुहेतया पावकवस्मगुं शिवो भवाग्ने पावकरोतिका समुद्रया देवजीवः आयेमन्वक्षि यक्षिजः सौं न सनः पावकदिवोऽग्ने देवा इवावः उपयज्ञगुं यविश्चनः पावकया यस्ते यसितयन्त्या कृपा सामन्नुतसो न पान्यातुर्वन्ना यामते यामन्नेत सस्य नूरणया आयुयो गृणेन तद्विधाणो अजरः नमस्ते हर्षे सोचिके नमस्ते स्वचिके अन्नास्य स्मवन्ते जया